गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनम् महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धेनामवित्र्यवतो वाग्देव्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ओम् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं रतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुभरों गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितं तारेण रुद्धम् एतत्तव मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं विन्दुरुत्तररूपम् नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निचर्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शोर्पकर्णकं रक्तवाससं
రక్తగంధానులిప్తాంగం రక్తపుష్పైః సుపూజితం భక్తానుకంపినం దేవం జగత్కారణమచ్యుతం ఆవిర్భూతం చ సృష్ట్యాదో ప్రకృతేః పురుషాత్ పరం ఏవం ధ్యాయతి యో నిత్యం స యోగే యోగినాం వరః నమో వ్రాతపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తే అస్సు లంబోదరాయైకదంతాయ విఘ్న వినాశినే శివసుతాయ శ్రీవరదమూర్తయే నమో నమః ఏతదథర్వశీర్షం యోధీతే స బ్రహ్మ భూయాయ కల్పతే స సర్వ విఘ్నైర్న బాధ్యతే స సర్వత్ర సుఖమేధతే స పంచమహాపాపాత్ ప్రముచ్యతే సాయమధీయానో దివసకృతం పాపన్నాశయతి ప్రాతరధీయానో రాత్రికృతం పాపన్నాశయతి సాయం ప్రాతః ప్రయుంజానో పాపో భవతి సర్వత్రాధేయానోపవిఘ్నో భవతి ధర్మార్థకామమోక్షం చ విందతి ఇదమథర్వశీర్షమశిష్యాయ నధేయం యో యది మోహాద్దాస్యతి స పాపీయాన్ భవతి సహస్రావర్తనాద్యయం కామమధీతే తంతమనేన సాధయేత్ అనేన గణపతిమభిషించతి స వాగ్మి భవతి చతుర్థ్యామనశ్నం జపతి స విద్యావాన్ భవతి ఇత్యథర్వణ వాక్యం బ్రహ్మాద్యావరణం విద్యాన్న బిభేతి కదాచనేతి యో దోర్వాంగురైర్యజతి స వైశ్రవణోపమో భవతి యో లాజైర్యజతి స యశోవాన్ భవతి స మేధావాన్ భవతి యో మోదక సహస్రేణ యజతి స వాంఛిత ఫలమవాప్నోతి యః సాధ్య సమిద్ధర్యజతి స సర్వం లభతే స సర్వం లభతే అష్టో బ్రాహ్మణాన్ సమ్యగ్రాహయత్వా సూర్యవర్చస్వీ భవతి సూర్యగ్రహే మహానద్యాం ప్రతిమా సన్నిధౌ వా జప్త్వా సిద్ధమంత్రో భవతి మహావిఘ్నాత్ ప్రముచ్యతే మహాదోషాత్ ప్రముచ్యతే మహాప్రత్యవాయాత్ ప్రముచ్యతే స సర్వవిద్భవతి స సర్వవిద్భవతి య ఏవం వేద ఇత్యుపనిషత్ భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైస్తుష్టువాగుంసస్తనూభిः వ్యశేమ దేవహితం యదాయుః స్వస్తి న ఇంద్రో వృద్ధశ్రవాః స్వస్తి నః పూషా విశ్వవేదాః స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాతు ఓం శాంతి శాంతి శాంతిః ఉపశాంతయే స్మృతే సకల కళ్యాణం భాజనై యత్ర జాయతే పురుషంతమజన్నిత్యం వ్రజామి శరణం హరిం శంఖ చక్ర గదా పాణే ద్వారకా నిలయాచ్యుత గోవింద పుండరీకాక్ష రక్ష మాం శరణాగతం ఓం విష్ణుర్విష్ణుర్విష్ణుః గంగే చ యమునే చైవ గోదావరీ సరస్వతి నర్మదే సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు కురుక్షేత్రే గయా గంగా ప్రవాసే పుష్కరాణి చ ఏతాని పుణ్యతీర్థాని సంకల్పకాలే భవంతిః ఓం విష్ణుర్విష్ణుర్విష్ణుః ఓం శ్రీమద్భగవతో మహాపురుషస్య విష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య శ్రీ బ్రహ్మణోన్హి ద్వితీయ పరార్ధే శ్రీ శ్వేతవారాహ కల్పే వైవస్వతమన్వంతరే అష్టావింశతితమే కలియుగే కలిప్రథమచరణే భోర్లోకే జంబుద్వీపే భరతఖండే భారతవర్షే ఆర్యావర్తైకదేశే ఉత్కలప్రదేశే పురుషోత్తమక్షేత్రే విక్రమశకే బౌధావతారే
पराभवनाम्नि संवत्सरे दक्षिणायने वर्षा ऋतौ महामाङ्गल्यप्रदमासोत्तमे मासे आषाढमासे शुक्लपक्षे तृतीयायां तिथौ भृगुवासरे मघानामधेय नक्षत्रे व्यतिपात योगे गरकर्णे कर्करासौ स्थिते श्रीभास्करे सिंहरासौ स्थिते चंद्रमसि कर्करासौ स्थिते देवगुरौ शेषेषु ग्रहेषु यथास्थानस्थितेषु सत्सु एवं गुणगण विशेषण विशिष्टायां शुभ पुण्यतिथौ शिवगोत्रोद्भवस्य पुष्पादैव देवत्याः श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य वीरमल्लाराजश्रेणो नामधेयस्य श्री जगन्नाथ प्रीत्यर्थे तुलसीं समर्पयामि। विश्वामित्रगोत्रोद्भवस्य इन्द्रामेनने देवत्याः शान्तामेनने देवत्याः गदाधरन्नायर नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। कपिलगोत्रोद्भवस्य रविराजजी नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। पाल्थे गोत्रोद्भवस्य पाल्थे राजनायक पाल्थे राजलक्ष्मी बाई पाल्थे तीर्थ श्री पाल्थे यशश्री नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। शेखगोत्रोद्भवस्य महमूद रफी नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। कोनालागोत्रोद्भवस्य चिन्नी देवत्याः रामाराव नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य कुजानायर देवत्याः वीजुनायर नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। विष्णुगोत्रोद्भवस्य सुहासहरि नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। नंदीश्वरगोत्रोद्भवस्य अनिलकुमार मुमुगोटी शैलजा अरुणा आर्यन मुमुगोटी श्रीनाथ मुनुगोटी नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। नागुलागोत्रोद्भवस्य उदयमज्जी नामधेयस्य पद्मामज्जी नामधेयस्य परणीता श्रीमज्जी नामधेयस्य मन्वितमज्जी नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। मेधनाकुलगोत्रोद्भवस्य गजवल्ली मोहनराव नामधेयस्य गजवल्ली कुमारी नामधेयस्य गजवल्ली श्रावणी देवत्याः गजवल्ली साई नरेन्द्र नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य पवन दरयानानि नामधेयस्य सोनी दारयनि देवत्याः नित्यादारायनि देवत्याः हिरा हाती रामानि देवत्याः श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। मनशांगुल गोत्रोद्भवस्य सुरेखा चंद्रशेखर नामधेयस्य श्री चेनु अमित नामधेयस्य अमित चेगु आदिराजु नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। कौशल गोत्रोद्भवस्य विकास मेन्द्रो नामधेयस्य विशालमेन्द्रो नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। वनसंज्ञक ऋषिगोत्रोद्भवस्य गुंडाश्रीनिवास नामधेयस्य गुंडाश्री तथा नामधेयस्य गुंडाश्रीकर नामधेयस्य गुंडा नवीना नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। विश्वामित्र गोत्रोद्भवस्य बालकृष्ण ए कुलकर्णी प्रसाद वी कुलकर्णी श्रुति पी कुलकर्णी भाग्यश्री वी कुलकर्णी नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य टी सांब शिवराव नाम लक्ष्मी नामधेयस्य वेंकटेश्वरलु विरम्मा देवत्याः श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। विश्वामित्र गोत्रोद्भवस्य अमन नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। गुडिपाल गोत्रोद्भवस्य एम भास्कर रेड्डी नामधेयस्य लक्ष्मी देवत्याः राहुल नामधेयस्य रश्मिदा देवत्याः श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। काश्यप गोत्रोद्भवस्य खुशबू कुमारी देवत्याः पीयूष कुमार नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। विष्णुगोत्रोद्भवस्य मुंडे गिरिबाबू नायक नामधेयस्य भुक्ता कविता देवत्याः एम भानुप्रकाश नामधेयस्य नायक एम राजू सिंधुजा
नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य बक्कोल्लाशङ्करनामधेयस्य बक्कोल्लापावनि देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। वसिष्ठगोत्रोद्भवस्य मिसेज सुषमा गुलुरो नामधेयस्य छायाशङ्करनामधेयस्य शौर्यनामधेयस्य श्रीमते देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य प्रीतिकुमारी देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। गार्गेय गोत्रोद्भवस्य श्रीरामकृष्णप्रसादनामधेयस्य श्रीतुलसीरानी देवत्याः श्रीमुरली मोहननामधेयस्य कृष्णादेवत्याः पिबि शामिलीं नामधेयस्य पद्मायेश नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य जी परमेश्वर पार्वती नामधेयस्य समन्वये देवत्याः मोक्षित रेड्डी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य गोपालयन शेठ नामधेयस्य सुनंदाजी शेठ देवत्याः राहुलजी शेठ नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पुष्पोनुरुकुटुम्बगोत्रोद्भवस्य कुल्लादेवेन्द्रनामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य शारवणा स्वामी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। विष्णुगोत्रोद्भवस्य मोहन देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य वन्दारु मारुतिप्रसाद नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कौशिकसगोत्रोद्भवस्य जीवीएस शास्त्री नामधेयस्य जीवीएलआर के मोगन नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य आशुष शेट्टी नामधेयस्य अलिवा ज्योतिषेठी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। विष्णुगोत्रोद्भवस्य मिसेजे एन भाग्यलक्ष्मी नामधेयस्य जयप्रकाश नामधेयस्य धीथ्याजे रेड्डी देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। मन्नेला गोत्रोद्भवस्य नम्रता सनेवुनिया नामधेयस्य राघवुलो सनेवुनिया नामधेयस्य जयदेवनंदा नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। आत्रेय गोत्रोद्भवस्य प्रवीण ऊर्षैम नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य एतिकोटा कृष्णमूर्ति नामधेयस्य एतिकोटा वरलक्ष्मी देवत्याः सुब्रह्मण्य एतिकोटा नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पमिडी पल्ला गोत्रोद्भवस्य वसुसुपति शिवशंकरराव नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। आलम्बायन गोत्रोद्भवस्य भावेश साहा नामधेयस्य सोमश्रीपात्रा साहा देवत्याः रुद्रांशी साहा देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शोभनोल्ला गोत्रोद्भवस्य बुय्यरु सांबिरेड्डी नामधेयस्य बुय्युरु यामिनी देवत्याः बुय्युरु सोनाक्षी सिरिदेवत्याः बुय्युरु निखिला देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। रामानुजगोत्रोद्भवस्य अरुणादेवत्याः सन्दीप नामधेयस्य प्रदीप नामधेयस्य कीर्तना देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पल्लकय गोत्रोद्भवस्य रविकुमार गडपेल्ली नामधेयस्य सुदीक्षा गडपेल्ली नामधेयस्य कविता गडपेल्ली देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। भरद्वाज गोत्रोद्भवस्य श्री कृष्ण यशस्वी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पेडिपल्ला गोत्रोद्भवस्य वेङ्कटनागेन्द्रप्रसाद नामधेयस्य नागलक्ष्मी शेषकुमारी देवत्याः ब्रजेश मनस्विनी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। जमदग्निगोत्रोद्भवस्य रमेश उत्तरा भाद्रपद नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पगिडी पल्ला गोत्रोद्भवस्य कोटागिरी प्रवीण नामधेयस्य नागवेंकटश्रावणी देवत्याः हितेश श्रीरंगा नामधेयस्य वेदार्यन श्रीरंगा श्री नामधेयस्य श्रीजगन्नाथप्रीतये
तुलसीं समर्पयामि। पशुपालगोत्रोद्भवस्य रेणुकादेवत्याः श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। उपनीलागोत्रोद्भवस्य तुम्मुलावल्ली नामधेयस्य धात्रिरामचन्द्ररेड्डी नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। वसवन्तब्रह्ममतोषे गोत्रोद्भवस्य ऐं श्वेता नामधेयस्य ऐं राजब्रह्मदेवत्याः ऐं वेधा नामधेयस्य ऐं साई ऋषि नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य ऐं सोमशेखरनामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। विष्णुगोत्रोद्भवस्य सौमित्री वीटी जयश्री श्री आर्यमन आदित्य नामधेयस्य वर्णिकादेवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पेडापल्लागोत्रोद्भवस्य मोङ्गती नरसिंहस्वामी नामधेयस्य मोङ्गती राजराजेश्वरी देवत्याः मोङ्गती साई श्री संध्या देवत्याः मोङ्गन्ती नागा वेङ्कटसाई देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कावडी गोत्रोद्भवस्य राजशेखर कावडी नामधेयस्य सागरिका कडाबाला नामधेयस्य मोनिता कावडी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। हरिदास गोत्रोद्भवस्य पी शेषगिरिराव नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पैडिलपाल गोत्रोद्भवस्य वडपल्ली जगन्नाथराव नामधेयस्य वडपल्ली रामलक्ष्मी देवत्याः वडपल्ली दत्तु नामधेयस्य वडपल्ली शिवनागेन्द्र नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। चेरुगूरि गोत्रोद्भवस्य देवीनेनि मोहन नामधेयस्य देविनेनि पद्मा देवत्याः देवनेनि धर्मतेजा नामधेयस्य डी अविनाश चौधरी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। मुदीनोल्ला गोत्रोद्भवस्य बालवेंकट सुब्बारेड्डी नामधेयस्य वेंकटलक्ष्मी देवत्याः मल्लिकार्जुन रेड्डी नामधेयस्य सुब्बुलु नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। मुदनोला गोत्रोद्भवस्य बालवेंकट सुब्बारेड्डी नामधेयस्य वेंकटमणिमाला देवत्याः वेंकटमोक्षदरेड्डी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पगड तंगेडु गोत्रोद्भवस्य एन वरप्रसाद नामधेयस्य एन अनिता देवत्याः एन रुचिता देवत्याः एन निशांत नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। वशिष्ठगोत्रोद्भवस्य अश्विन पटेल नामधेयस्य मेहरू नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। ओथरी गोत्रोद्भवस्य अनिफ ओथुरी नामधेयस्य अनिशा ओथुरी नामधेयस्य रूहिणा ओथुरी देवत्याः अनिशा ओथुरी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य प्रीति देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य तरुणभट्टाचार्य नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। दैवगोत्रोद्भवस्य रोथु गंगाराम लक्ष्मी देवत्याः गंगास्वामी नामधेयस्य संध्या देवत्याः शैलजा देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कौंडिन्यस्य गोत्रोद्भवस्य जय साई किरण नामधेयस्य जय सुरेखा शंकर नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। यादृशे गोत्रोद्भवस्य गोशिकोंडा श्रीनिवास नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। गंगा गोत्रोद्भवस्य दुगाना रामाराव नामधेयस्य दुगाना जयालक्ष्मी देवत्याः दुगाना लक्ष्मणा राव नामधेयस्य दुगाना अगस्त्य नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। नागुलगोत्रोद्भवस्य मिशाला पुरुषोत्तम नामधेयस्य मिशाला नागा सुनीता नामधेयस्य मिशाला तनोजार के पवन नामधेयस्य मिशाला राहुल नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कौंडिन्यस्य गोत्रोद्भवस्य उमामहेश्वरराव नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। अत्रयस्य गोत्रोद्भवस्य के वेंकटेश्वरराव नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पैडिपालगोत्रोद्भवस्य वेंकटलक्ष्मी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। सूर्यगोत्रोद्भवस्य ए सत्यनारायण नामधेयस्य
एं कलावती नामधेयस्य एं देमोदम्मा नामधेयस्य ए उदय कैलास नामधेयस्य ए शिरीषा नामधेय देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। मोद्गल्य गोत्रोद्भवस्य दीपकरञ्जनसेन नामधेयस्य सुनन्दासेन नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कावडि गोत्रोद्भवस्य भोज्यगन्नि वेङ्कट शिवुडु नामधेयस्य भोज्यगन्नि विजयलक्ष्मीदेवत्याः भोज्यगन्नि होष्णिका देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। आह्वान ब्रह्मर्षि गोत्रोद्भवस्य सप्तेनपल्ली श्रीधरनामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। आर्यगोत्रोद्भवस्य तुलसी राम नामधेयस्य राधम्मा नाम देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। जलनीलगोत्रोद्भवस्य श्रीकोंडा मल्लेशम नामधेयस्य श्रीकोंडा सुनीता देवत्याः श्रीकोंडा पवनकुमार नामधेयस्य श्रीकोंडा संकीर्तना देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य आदिदेव सिद्धार्थ पायल अनिल नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य विजय वालिका नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। रेन्तकुल गोत्रोद्भवस्य नरेशनीला नामधेयस्य अनुषानीला देवत्याः आद्यानीला देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कौशलगोत्रोद्भवस्य राजीव कापुर नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। पुरोकुत्सगोत्रोद्भवस्य वेङ्कटेश नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। मोग्गिलीपुलगोत्रोद्भवस्य कानिपाकमहारिका कानिपाकम संव्रती नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। हारितसगोत्रोद्भवस्य सोमंची वंशीकृष्ण देवत्याः अनुसूया श्रीदेवी देवत्याः सोमंची विष्णुप्रिया देवत्याः सोमंची राधामृता देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। धनुंजय गोत्रोद्भवस्य सत्यनारायण राजू नामधेयस्य शैलजा देवत्याः संजय सत्यसाई वर्मा नामधेयस्य सोहन साई वर्मा नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। वशिष्ठगोत्रोद्भवस्य सुनीता देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। चरकुमलगोत्रोद्भवस्य म्याकला राजेशम नामधेयस्य म्याकला लक्ष्मीबाई देवत्याः म्याकला अश्विनी नामधेयस्य म्याकला ईशा नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कौशिकगोत्रोद्भवस्य रघुकुमार नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। अल्लमीश फार गोत्रोद्भवस्य डी रमेश नामधेयस्य सुशील नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य वर्षा निहत सुतपा पराशर गोत्रोद्भवस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। नबिल गोत्रोद्भवस्य वीरलापटी वेंकटेश्वरलु नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कौशिक गोत्रोद्भवस्य कार्तिकेय शुक्ला नामधेयस्य कालिंदी शुक्ला देवत्याः मीमांसा शुक्ला देवत्याः झिल्ल शुक्ला देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य रापोलु रवि नामधेयस्य शैलजा देवत्याः महिता देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य केएस जगदीशा नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। सनातनगोत्रोद्भवस्य देवराज ममता नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य गीतांजलि प्रधान नामधेयस्य सपनकुमारदास नामधेयस्य सान्विदास नामधेयस्य धनुर्धर प्रधान नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। विश्वामित्रगोत्रोद्भवस्य मनोज महाबलेश्वर भट्ट नामधेयस्य श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। कौंडिन्यसगोत्रोद्भवस्य एं श्रीनिवास लक्ष्मणराव नामधेयस्य एं गंगा ज्योतिना देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि। पगडालगोत्रोद्भवस्य कविता देवत्याः श्रीजगन्नाथ प्रीते तुलसीं समर्पयामि।
गौतमगोत्रोद्भवस्य स्वप्लिनाधागे नामधेयस्य दर्शनाधागे नामधेयस्य महानंदाधागे नामधेयस्य रक्षितधागे नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। येडुल गोत्रोद्भवस्य येडुला रामजनेयुलु नामधेयस्य येडुला सरस्वती देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। तडगपल्ले गोत्रोद्भवस्य कुंभरी रेणुका नामधेयस्य कुंभरी नरसिंहुलु नामधेयस्य कुंभरी प्रशांत नामधेयस्य श्री कुंभरी महेश नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। हरिदशगोत्रोद्भवस्य रम्याके नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। आलम्बायनगो कश्यपगोत्रोद्भवस्य नंदिनी सरकार आलम्बायाजी नामधेयस्य सैकतदास काश्यपजी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। ऋषुममिलगोत्रोद्भवस्य मच्चा सुब्रह्मण्यं नामधेयस्य गोग्गी हितश्री नामधेयस्य मच्चा साई षण्मुख नामधेयस्य मच्चा तन्विका साई सुपर्णा नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। भरद्वाजगोत्रोद्भवस्य आलोकनंदा नामधेयस्य निखिलानंदा नामधेयस्य मंजुनंदा नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पुनता गोत्रोद्भवस्य नारायणमूर्तिके नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शेखगोत्रोद्भवस्य रमीना मस्तान रफाहत माज नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य सुविधा नामदेवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। अत्रिगोत्रोद्भवस्य दडुगुल्ला लोकेश दडुगुल्ला लावण्य दडुगुल्ला सरस्वती अभिनया नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य मुरलीमोहन नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। भरद्वाजगोत्रोद्भवस्य नागेन्द्रराव पद्मजा प्रणीतश्रुति नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। वशिष्ठगोत्रोद्भवस्य मृदुला समृद्ध साकेत मंगला नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। वंशलगोत्रोद्भवस्य अभीप्सा तुलशान वनिताग्रवाल अक्षय तुलशान नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य पुनीत नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। चंडेश्वरगोत्रोद्भवस्य कादरी रमेश ललिता नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। गंगाधरी गोत्रोद्भवस्य वलिगोंडा शिवशंकर वलिगोंडा रामस्वामी वलिगोंडा सलम्मा वलिगोंडा सुजाता नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। श्रीवत्स महर्षि गोत्रोद्भवस्य वेडागला शिवकुमार नामधेयस्य वेडागला गौतम नामधेयस्य वेडागला रेवती वेडागला रूपश्री देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। मार्कंडेय गोत्रोद्भवस्य अप्पाराव जानकी सिंहाचलम नागा वेंकट दुर्गा रानी देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। विष्णुगोत्रोद्भवस्य राज्यलक्ष्मी कीर्ति सुमना सौहार्द नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। बृहंत महर्षि गोत्रोद्भवस्य बुधिता पवनकुमार साई भास्कर लक्ष्मी बुधिता गीतांश नागश्री बुधिता राजेश्वरी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। काशीगोत्रोद्भवस्य सोदे रविकिरण नामधेयस्य सोदे सत्यवाणी नामधेयस्य सोदे मोक्षश्री देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। धनिकुलगोत्रोद्भवस्य वंदररेड्डी नामधेयस्य वंगारु शिवकुमार नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। भरद्वाजगोत्रोद्भवस्य वेणु वेंकटराव नामधेयस्य लक्ष्मी वेंकट मानसा नामधेयस्य कृष्णंग नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पुष्पपालगोत्रोद्भवस्य टी.एम. नागराजन नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। नुटिनोल्ल गोत्रोद्भवस्य के वेणुकृष्ण देवत्याः श्री जगन्नाथप्रीतये तुलसीं समर्पयामि। पांडवलु गोत्रोद्भवस्य श्री बालकृष्ण डी निहारिका डी साई द्वैता डी साई आदित्य गो नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। मुनुगुल गोत्रोद्भवस्य अंधवरपु तिरुमलाराव नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। अक्षन्तलगोत्रोद्भवस्य प्रीतम
मधुनाला नामधेयस्य आनंदराव मधुनाला नामधेयस्य सुधारानी नामधेयस्य मधुनाला शिवानी मधुनाला नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। वसुनुटी गोत्रोद्भवस्य तोटा देवेंद्र तोटा मौनिका तोटा ऋतिका तोटा अद्वैत नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। पूडिपाल गोत्रोद्भवस्य पाडला नरसिंहराव पाडला जया पाडला जितेश नामधेयस्य पाडला चैतन्य राम नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। कौंडिन्यस्य गोत्रोद्भवस्य वेदावती रंगनाथ शास्त्री नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। गौतमस्य गोत्रोद्भवस्य लीला गोवेरु वेंकटश्री गणेश वेंकटसाई गोकुल नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। गौतम गोत्रोद्भवस्य लीला गोवेरु वेंकटश्री गणेश वेंकटसाई गोकुल नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। इंद्रजुल गोत्रोद्भवस्य नगराज कुमारी नामधेयस्य प्रताप नामधेयस्य देव्या देवत्याः योक्षित नामधेयस्य राजेश नामधेयस्य भव्या देवत्याः रवितेजा नामधेयस्य गंगादेवी देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। ओरुनोल्लो गोत्रोद्भवस्य सत्य हनुमान नामधेयस्य गोपीनाथ नामधेयस्य प्रद्युम्न आराध्यना देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। विष्णुगोत्रोद्भवस्य कृष्णा शिवा नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। वृषभगोत्रोद्भवस्य चल्ला श्रीनाथ नाग चल्ला श्रीजानाथ श्री नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। मार्कंडेय गोत्रोद्भवस्य सूर्यप्रकाश सूर्यज्योतिश्वेता सरयु सत्यवती नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। मुदनोल्ल गोत्रोद्भवस्य हलवल्ल रेड्डी मांडा पद्मा मांडा देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। कश्यप गोत्रोद्भवस्य अरुणा देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। देवनी चेरुवु गोत्रोद्भवस्य नगरं श्रीशैलं स्वप्ना प्रणवी मणिदीप नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य शिवगोत्रोद्भवस्य भगवती देवत्याः श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि। मोसब्रोयेन गोत्रोद्भवस्य आदिनारायण लक्ष्मीदेवी षण्मुखश्री रम्याश्री नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। भारद्वाज गोत्रोद्भवस्य शोभा श्यामसुंदर नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। हरिदास गोत्रोद्भवस्य चित्रादेवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। जन्नेयल्ल गोत्रोद्भवस्य श्रीकांत कापाराधिका के गौतम के नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। रेणुका गोत्रोद्भवस्य शिवप्रसाद शिवलिंगय्या नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। पुनगशील गोत्रोद्भवस्य वंदारो सुब्बाराव वंदारो नो मनोहरी वंदारो नागराज वंदारो कीर्ति देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य शांतराजु नामधेयस्य पुट्टम्मा देवत्याः थिम्मय्या देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। कुमारगिरी गोत्रोद्भवस्य जनार्दन नायडु नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। हरिदास गोत्रोद्भवस्य गुरुराजाचार नामधेयस्य केते भारती देवत्याः श्री श्रीनिवासाचार नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। कोडिपाल गोत्रोद्भवस्य मज्जी सत्यनारायण नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। भरद्वाज गोत्रोद्भवस्य निर्वाण कुमार सेन नामधेयस्य दीपासेन देवत्याः नीलोमा कुसुम सेन देवत्याः देवांशी देवार्थ नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। मौद्गल्य गोत्रोद्भवस्य मौसमी सेन नामधेयस्य विरूपाक्ष विश्वास नामधेयस्य विन्धिशिखा विश्वास नामधेयस्य जोया विभूति विश्वास नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। वेरंबोइन गोत्रोद्भवस्य कुमाराम प्रभाकर नामधेयस्य कोमाराम राज्यलक्ष्मी देवत्याः कोमाराम अन्हुया देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। पेडीपाल गोत्रोद्भवस्य टी सुरेश कुमार नामधेयस्य अनंतालक्ष्मी नामधेयस्य हर्षिता नागवल्ली नामधेयस्य ऋषिकसवा नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि। पेडिकलशिल्ल गोत्रोद्भवस्य कीर्तिभूषण सोमा देवत्याः श्वेता सोमा देवत्याः साई सान्विका सोमा देवत्याः साई
अव्यान सोमदेवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य मरगाना नागेश्वरराव नामधेयस्य मरगाना बालदुर्गादेवत्याः मरगाना षण्मुखप्रिया देवत्याः श्रीजगन्नाथप्रिये श्रीप्रीतये तुलसीं समर्पयामि। पगिडी पल्लगोत्रोद्भवस्य दुर्गाराव नामधेयस्य पेड्डीटल्लु नामधेयस्य नागवेंकटरामकृष्ण नामधेयस्य अनुषादेवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। चन्द्रेश्वरगोत्रोद्भवस्य मन्त्री नागराजनामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। निगम ब्रह्मर्षिगोत्रोद्भवस्य मीनाक्षी दुर्गा भवानी देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। नागेश्वरगोत्रोद्भवस्य उरिटी रमेश दीपिका कौशिक नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कण्वगोत्रोद्भवस्य बी सुधारानी देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पसिदी पाल्लागोत्रोद्भवस्य डी जयलक्ष्मी देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पिद्दी पल्लागोत्रोद्भवस्य एस एच राव नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पिद्दी पल्लागोत्रोद्भवस्य लावण्या देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पिद्दी पल्लागोत्रोद्भवस्य उत्थेजनायुडु नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। वेन्नोल्लागोत्रोद्भवस्य आदर्शरेड्डी नामधेयस्य जगन्नाथप्रीतये तुलसीं समर्पयामि। गण्डसिरिगोत्रोद्भवस्य तुलसी रमेश राधिका साई शरथ नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य शिवशंकरजी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। मार्कण्डेयगोत्रोद्भवस्य मारुथु ताताराव नामधेयस्य संध्याराणी देवत्याः गगनश्री देवत्याः चार्विग रामास्वामी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। ससर्लागोत्रोद्भवस्य पाथे पोल्ली यादगिरी नामधेयस्य पाथे पोल्ली स्वरूपा देवत्याः पाथे पोल्ली साई वामशी देवत्याः पाथे पोल्ली अखिल नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। यदुऋषि गोत्रोद्भवस्य ललिता देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य श्रीहर्षवर्धन स्वामी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। तलंतु गोत्रोद्भवस्य स्निग्धे गंगाराजु नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। मनुमहर्षि गोत्रोद्भवस्य आर श्रीनिवास मूर्ति विमला अक्षय नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। अक्षंतर गोत्रोद्भवस्य वेंकटेश यारल्ला नामधेयस्य यारल्ला उमारानी देवत्याः यारल्ला भरणी देवत्याः यारल्ला यदम्मा देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। भारद्वाज गोत्रोद्भवस्य वीयसीयु एम शास्त्री नामधेयस्य पत्नी विवि श्रीदेवी नाम देवत्याः पुत्रः विवि एस श्रीचरण नामधेयस्य वी कार्तिकेय सुहास नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य पवित्र देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। जलनिधि गोत्रोद्भवस्य राहुल साई नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। प्रयत्नस गोत्रोद्भवस्य चिर्रा बुर्री श्याम सुंदर नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पालुकगोत्रोद्भवस्य विविआर विनोद कुमार नामधेयस्य सुष्मिताजी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। गार्गेय गोत्रोद्भवस्य शिवलिंगम लिंगब्बा लक्ष्मीपति नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। विपल्ला गोत्रोद्भवस्य वरसत्यप्रकाश श्रीलक्ष्मी पर्धुनाग साई श्रीराम साई श्रीराम नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। पद्मशील गोत्रोद्भवस्य दुर्गाराव नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। साके गोत्रोद्भवस्य चेरुगु रमेश नामधेयस्य भूमिका चेवुरु भव्यश्री चेवुरु लक्ष्मीदेवी देवत्याः श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कावडी गोत्रोद्भवस्य नरसिंहलो शिवम्मा देवत्याः चंद्रकला जानकी देवत्याः संजीवकुमार नामधेयस्य दत्तात्रेय नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। गौतमस गोत्रोद्भवस्य भानुमूर्ति पद्मावती पीएस वीएस चैतन्य पीएन वीएस आरएस आदित्य
नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। मेदिपालगोत्रोद्भवस्य सिंगिरेड्डी सृजनरेड्डी नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। पद्मिनी पमिदिपालगोत्रोद्भवस्य अपर्णा दीपसाई श्रीजा मुरलीकृष्ण नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य शिववसनगौड़ा देवक्का प्रवीण मंजुला संतोष लिखित प्रतीका शैलजा बसवराज नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। फैसाला गोत्रोद्भवस्य VSS रामचंद्रराव नामधेयस्य ललिता देवत्याः चंद्रकिरण नामधेयस्य कृष्ण सुमंत नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। गंगाधारी गोत्रोद्भवस्य नकरकान्तिरामु नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। जनकुलगोत्रोद्भवस्य रामा शिवा नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य ज्ञान श्रीचरण हेत्विका राम नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। नुनावदगोत्रोद्भवस्य प्रियंका देवत्याः श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। पगडिपुल्ला गोत्रोद्भवस्य गुरुनारायण गीतांजलि रत्नम्मा शिवकृष्ण नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। गोमाण्डल गोत्रोद्भवस्य श्रीनिवासुलु नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य बोरा लक्ष्मणराव नामधेयस्य बोरा जानकीदेवत्याः श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। धन्वन्तिगोत्रोद्भवस्य महुआसेन देवत्याः श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। इत्थमुक्कल्ला गोत्रोद्भवस्य पेर्निसूर्यतेजा नामधेयस्य पेर्निस्वाति देवत्याः पेर्निसाई तन्वी देवत्याः श्रीपेर्नि वृन्दानन्दिता नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। पोक्षकुलगोत्रोद्भवस्य श्रीकार्तिक श्रीनिवास डी अनंत पद्मनाभय्य ए जयप्रकाश ए श्रीवल्ली नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। गौतमगोत्रोद्भवस्य सत्यनारायण मंदापति शैलजा सत्या मंदापति श्रीनिवास सी मंदापति प्रसीदा मंदापति नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य मेखला राजा रत्नम मेखला अखिल मेखला राजश्री मेखला पुरी जगन्नाथ नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य विजयमुथो भास्करन् नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। चिवरमहर्षिगोत्रोद्भवस्य नागराजो देवुलपल्ली लावण्य देवुलपल्ली प्रणवी देवुलपल्ली पवन मनीष देवुलपल्ली नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवानन्दुलगोत्रोद्भवस्य वरंगटी रवि नामधेयस्य अरुणादेवत्याः वरंगटी विनय नामधेयस्य श्राव्या देवत्याः अभिषिक्ता भार्गवी पे पापा आन्विका भार्गवी ची पापा नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। चतुरोटला गोत्रोद्भवस्य अन्नापुरेड्डी ब्रह्मारेड्डी अन्नापुरेड्डी रमणा नामधेयस्य अन्नापुरेड्डी अशोकरेड्डी नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। घंगासगोत्रोद्भवस्य योगेन्द्रपूर्वायुमिका रोशनी देवी नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। देवराजसगोत्रोद्भवस्य रामचंद्र वाराणसी मंजुप्रसाद वाराणसी नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। कश्यपगोत्रोद्भवस्य अनुपम गुहराय नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। पमिडिपालगोत्रोद्भवस्य जोगेन्द्रप्रसाद नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। अयोध्यागोत्रोद्भवस्य माधविलता नामधेयस्य साई नितिन कुमार नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। गौतमगोत्रोद्भवस्य सुदीप्तो बोस नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। लासागोत्रोद्भवस्य पासंग डिके तामंग नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य स्रवन्ती कंभम पाटी नामधेयस्य श्रीजगन्नाथप्रीतये तुलसीं समर्पयामि। कौंडिन्यक्षगोत्रोद्भवस्य रघुमणि नामधेयस्य श्रीजगन्नाथप्रीते तुलसीं समर्पयामि। शिवगोत्रोद्भवस्य आर
काशी विश्वनाथ चौधरी नामधेयस्य शर्मिला देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि कुलस्य च गोत्रोद्भवस्य नवलकांत सेठी नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि भारद्वाज गोत्रोद्भवस्य श्री विद्याहार देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि कौंडिन्य गोत्रोद्भवस्य नागेश्वरम् कीर्ति श्रीनिवास कीर्ति गंगा भवानी कीर्ति तेजांश कीर्ति नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि कश्यप गोत्रोद्भवस्य केयूर होरेश साह नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि मार्कंडेय गोत्रोद्भवस्य उम्मालेट्टी उम्मा महेश्वरराव उम्मालेट्टी मधुर मीनाक्षी उम्मालेट्टी वर्षित जोन्नादुल्ला राजेश्वरी नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि बथुलस गोत्रोद्भवस्य हरिशर्मा हरि सत्यवती हरि हृषिकेशवर्धन हरि गोपिका श्री वर्षिता नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि पिपुल्लु गोत्रोद्भवस्य वाई वी महेश्वर रेड्डी नामधेयस्य वाई एस ज्ञानेश्वर नाम रेड्डी नामधेयस्य वाई एस लोकेश्वर रेड्डी नामधेयस्य के रामेश्वरम् लता देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि धर्मा गोत्रोद्भवस्य गणेश पत्न्यः हरिता धर्मेश नामधेयस्य श्री जगन्नाथ प्रीतये तुलसीं समर्पयामि विष्णुगोत्रोद्भवस्य महाबाबु नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि रापोला गोत्रोद्भवस्य कोंकुटला धर्मरेड्डी कोंकुंटला अभिलाष रेड्डी कोंकुंटला मैथिली रेड्डी तान्विका ऋत्विक नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि शिवगोत्रोद्भवस्य रोमन डिसूजा नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि शिवगोत्रोद्भवस्य कोटा अनिल प्रभाष कोटा सौधा कोटा निवेदिता कोटा रोषित नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि ऋषि गोत्रोद्भवस्य किरणलिंगम पल्ली नामधेयस्य कवितालिंगम पल्ली नामधेयस्य ऋत्विका देवत्याः देवी लिंगम पल्ली नामधेयस्य ध्रुवलिंगम पल्ली नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि नैध्रुव कश्यप गोत्रोद्भवस्य श्रीकर कश्यप से नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि विपरिशेट्ला गोत्रोद्भवस्य श्रीनिवास गोल्ला नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि उत्तगल्ला गोत्रोद्भवस्य सी.एच. अनिल कुमार नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि शिवगोत्रोद्भवस्य एन पल्लैया नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि शिवगोत्रोद्भवस्य शीलम कृषेन्द्र रेड्डी नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि नागुला गोत्रोद्भवस्य वासुदेव राव नामधेयस्य अप्पय्यम्म साहिति उदयश्री वरलक्ष्मी नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि कोर्धोनुल्ला गोत्रोद्भवस्य येलगोंडा वेंकटरेड्डी नामधेयस्य येलगोंडा सुगुणा देवत्याः येलगोंडा विनोद रेड्डी नामधेयस्य येलगोंडा प्रमोद रेड्डी देवत्याः श्री जगन्नाथ प्रीते तुलसीं समर्पयामि पयल्ला गोत्रोद्भवस्य रवितेजा प्रवालिका नामधेयस्य श्री जगन्नाथ प्रीते तुलसीं समर्पयामि ओम यज्जाग्रतो दूरमुदैते दैवन्तदो सुप्तस्य तथैवैते दोरङ्गमञ्ज्योतिषां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु अस्तु शिवसङ्कल्पः अस्मिन् संकल्पिते कर्मणि सिद्धिरस्तु शुभं भवतु शुभानि सन्तु ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति शांति शांतिः श्री जगन्नाथार्पणमस्तु नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। टांगण वंदिन चरण डोळ्यान पाहिन रूप तुझे प्रेमे अलंगिन आनंद पूजन भावे वाळीन म्हणे नामा
त्वमेव माता पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याधरणं त्वमेव सर्वं मम देव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरि गिरिधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे हरे राम